लिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं। दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। जगति दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। भवति दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। भवन्ति दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ते दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्। सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्। दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। दानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये ये लोके सज्जना पूजयन्ति ते ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्ति। दान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गतिदानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्ति। दान्ति सद्गति दानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गति दानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गति दानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति। दिव्यलिङ्गं ज्योतियुक्तं सुपूज्यं शान्तिदान्ति सद्गति दानशीलम्। ये लोके सज्जना पूजयन्ति ते सर्वे मोक्षभागी भवन्ति।